एतदर्थं सान्दीपने आश्रमेति तत्र श्रीकृष्णस्य उपस्थितिः एतदर्थम् अस्ति किमर्थमिति कृष्णं मध्ये जगद्गुरुरूपेण तत् कृष्णं मध्ये जगद्गुरु जगद्गुरुरूपेण तत् कृष्णमस्ति यत् परन्तु स एव गुरुः अर्थात् गुरुः भवति सर्वे सर्वस्य जनस्य सर्वसमाजस्य तदर्थमेव तत्र भगवता श्रीकृष्णेन गत्वा एव अध्ययनं कृत्वा गुरुसन्निकलनं सान्निध्यं गत्वा एव सर्वम् अधीत्येव स्वकीयं कार्यकौशलं प्रदर्शितवान् अनुनं ज्ञायते इति वयं पश्यामः चेत् सर्वत्र गुरुः महिमा पूज्यते अस्माकं पार्श्वे गुरुसखाः सन्ति ते सन्ति अस्माकं मार्गदर्शकाः कथम् इत्युक्ते ते प्रत्येकस्मिन् दिवसे सन्ध्यावन्दनं कृत्वा देवार्थनं कृत्वा अनन्तरं स्वाध्यायं कुर्वन्ति अस्माकं वैदिकपरम्परायाम् अत्र मुख्यं वर्तते स्वाध्याय अध्येतव्यम् अर्थात् स्वस्वशाखायाः अध्ययनम् अस्माभिः अवश्यमेव एते गुरुचरणाः सर्वदा एव अस्मान् प्रचोदयन्ति उद्बोधयन्ति प्रेरयन्ति तेषां मार्गदर्शनं वा अनुग्रहं सम्प्राप्य वयमत्र वयम् अत्र स्थास्यामः एतदर्थं भगवतः श्री जगन्नाथस्य सविधे प्रार्थयामि तेषां सकाशात् एव अस्माकं स्थितिः इदानीम् अत्र वर्तते तेषां सर्वदा एव तत्र मङ्गलं भवतु मङ्गलं कुर्वन्तु ते सुखेनैव तिष्ठन्तु इति अधिकं किमपि वक्तव्यं नास्ति गुरोः महिमा विषये भवन्तः सर्वे जानन्ति गुरोः अक्षरद्वयमेव पर्याप्तं गुरु इति अन्धकारात् आलोकम् इति अर्थात् अन्धकारात् आलोकं प्रति जानयति स एव गुरु इति सर्वत्र एव चर्चा वर्तते गुरुगीतायामपि अस्मिन् प्रसङ्गे तत्र चर्चा अपि दृश्यते अधिकं किमपि वक्तव्यं नास्ति केवलं गुरोः आशीर्वादमेव कामयेत् अधिकं किमपि विश्वाय करोमि।